अथाकीलिकम शिव शक्ति ज्योति सेवा केंद्र दुर्गा हनुमानगर चंदौली मुजौना समस्तीपुर संचालक पंडित शंभुकांत झा मुजौना नीरपुर समस्तीपुर जोशी कर्मकांडी एवं वास्तुशास्त्री मोबाइल नंबर 99 34 11 63 94 318 98 856 द्वारा सार्वजनिक प्रेषित। ओम नमः चंडिकायै विशुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुके श्रेय प्राप्तिमित्याय नमः सोमार्धराणि सर्वदेवा पठेद्यस्तु मन्त्रानामभिकीलकम् सोऽपि क्षेममवापनोति सत्तं जप तत्परः सिद्ध्यन्तुच्चाटनादीनि वस्तूनि सकलान्यपि एतेन असुतां देवी स्तोत्रबिन्देन सिद्ध्यति न मन्त्रो नौघं तत्र न किञ्चिदपि विद्यते विना जापेन सिद्ध्येत सर्वमुच्चाटनादिकम् समग्रान्यपि शेष्यन्ति लोके शङ्कां विमाङ्गः कृत्वा निमन्त्रयामास सर्वमेदमिदं शुभम् आस्तोत्रं वै चण्डिकायासु तत्यागोतं चकार सह समापनोति सुवर्णेन तां यथा वन्यमन्यन्त्रम् सोऽपि क्षेमवापनोति सर्वमेतन्न संशयः कृष्णायां वा चतुर्दश्यामश्चाम्यां वा समाहितः ददाति पदगृह्णाति नानि देखापसेध्यते इत्यङ्गरूपेण कीलेन महादेवेन कीलितं स एव क्षेमवाप्नोति तदा जप्त्वा न संशयः यो निष्कीलाङ्गविधायैन्याङ् नित्यं जपति संशोधं स्वसिद्ध्यः स गणस्तोऽपि गन्धर्वो जायते न चैवाप् तस्तस्य भयं क्वापि हि जायते नाप्मृतुवसङ्गजाते मृतो मोक्षमवा पुण्या ज्ञात्वा प्रारभकुर्वीत अकुर्बाणो विनश्यति ततो ज्ञात्वैव सम्पन्नोमिदं प्राप्यते बुजलैः सौभ्याग्यादि च जति किञ्चिद्दिश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं सनेस्तु जप्यमाने अस्मिन् स्तोत्रे सम्पतिरुच्यके भवत्येव समग्रापे ततः प्रारभ्यमेव तत् ऐश्वर्यन्त तत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षा स्तूयते सा न किञ्जने प्रथमं वर्षे देव्या ह्यग्रे भूत्वा स्तुतिस्तथा कीलके अङ्गसमाख्याता पश्चात् सप्सते स्तुतिः निष्कीलकन्ततः कृत्वा ख्याता निष्कीलकारणात् दिव्यासैव महाभक्त्या तेनाभिस्फला भवेत् जः स्तोत्रमे तदनुवा शरमं विकायाः श्रेयास्करं पठति वा यदि वास्तिनोत् साहिकं फलमवा व्यविराजते सो जायेत् स प्रियतमो मदिरे शरणं कीलकस्तोत्रं सम्पूर्णम्।